संस्कृत कार्यक्रम यद्भूत हितम तत्सतम का द्वितीय भाग। तदनंतरम बंध छेदम कृत्वा पुष्करणितः जलम बहिष्कृतवन्तः एवं प्रकारेण कति दिनानि व्यतीतानि। ग्राम्य जनाः ततः पंकोद्धारं कृत्वा पुष्करिणीं गभीरां कृतवन्तः। पुनः पंकम् आनीय शस्यक्षेत्रे प्रसारितवन्तः। एवं प्रकारेण ग्रीष्मकालः उपगतः। तदनन्तरं वर्षाकालः समायातः। वृष्टिः अभवत्। पुष्करिणी जलपूर्णा संजाता। तत्र निर्मलं शुद्धजलम् अवलोक्य सर्वे ग्रामजनाः प्रसन्नाः संजाता। तटपरिष्करणेन सर्वत्र सौविध्यमपि अनुभूतम्। सायंकाले ग्रामसभा अनुष्ठिता। तत्र ग्राममुख्यः कथयति, भो प्रियाः ग्रामवासिनः, भवन्तः पश्यन्तु, अधुना सर्वेषां प्रयत्नेन पुष्करणे जलं कथं निर्मलं जातम्। अतः इतः परं यदि कश्चित् जलं दूषयिष्यति, स अवश्यं दण्डनीयः भविष्यति। सर्वे ग्रामे सानन्दं सुखेन च निवसन्ति। एकदा स मुनिः तटे सरोवर तटे तं कृष्णं विलोक्य आहूतवान्। तं कृष्णं आश्रमं प्रति आनीय अपृच्छत्, अरे कृष्ण सत्यं किं ज्ञातं वा? कृष्णः सधीरं वदति, श्रीमन् न ज्ञातम्। मुनिः कथयति, अरे कृष्ण सत्यकथनेन केवलं सत्यं न भवति, यत् कल्याणकरम् इति जनकल्याणकरं प्राणिकल्याणकरं समाजकल्याणकरं मङ्गलप्रदं वचनं तदपि सत्यं भवति। छात्राः इमां कथां पितामही पुलोमजां कथयति। का पुलोमजा? पुलोमजा भवति पौत्री। इमां कथां पितामही पुलोमजां कथयति। का पुलोमजा? पुलोमजा भवति पौत्री। अनया कथया एतत् शिक्षणीयं यत् सत्यस्य वचनं श्रेयः, सत्यात् अपि हितं भवेत्। कथातः का शिक्षा लब्धा? यत् अस्ति तदेव सत्यं, सत्यं वचनं सर्वदा श्रेयस्करम्। सत्यवादीजनः सत्यवादीछात्रः प्रशंसनीयः भवति। यदि भवन्तः सत्यवादिनः भविष्यन्ति सर्वदा प्रशंसनीयाः भविष्यन्ति। सत्यमार्गेण जीवनयात्रा आनन्दं ददाति, सुखं ददाति। संस्कृतशास्त्रं कथयति, यत् सत्यं प्रियकरं तदेव सर्वदा वक्तव्यं, किन्तु अप्रियं सत्यं न वक्तव्यम्। अत्र असत्यं यदि समाजस्य हितं साधयति, कदाचित् असत्यम् अपि समाजस्य हितं कल्याणं करोति। प्राणिमात्रस्य कल्याणं करोति तदेव वस्तुतः सत्यं भवति। लोकहितकरं कार्यम् एव सत्यम् इति अत्र शिक्षा प्राप्यते। अयि छात्राः, विषयः समाप्तः। सम्प्रति कतिपयान् प्रश्नान् पृच्छामि, एकैकशः निर्भयम् उत्तराणि कथयत, चिन्ता मास्तु। ग्रामोपान्ते इति पदस्य कोऽर्थः? आम्, ग्रामोपान्ते इत्युक्ते ग्रामस्य उपान्ते, समीपे। तर्हि ग्रामस्य शेषभागे, यथेच्छं
इति पदस्य कोऽर्थः भवेत्? आम्, इच्छानुसारम्। अस्मिन् विषये कष्टशब्दाः प्रायतः न सन्ति। सन्धिविच्छेदं जानन्ति? अधुना प्रश्नं पृच्छामि। तत्रैव, तत्र युक्त एव, सोपि, आम, सः युक्त अपि, बहिरागत्य, आम, बहि युक्त आगत्य, सदैव, आम, सदा युक्त एव, अस्मिन् अवसरे, आम, अस्मिन् युक्त अवसरे, अहं यदा प्रश्नं पृच्छामि सम्यक् श्रुण्वन्तु छात्राः। जलेस्मिन्, जलेस्मिन्, आम, जले युक्त अस्मिन्। छात्राः, अधुना समासविषये अहं प्रश्नं पृच्छामि। भयं मास्तु, चिन्ता मग्नः, आम, चिन्तायां मग्नः, सप्तमी तत्पुरुष। अत्र कथं सप्तमी तत्पुरुष? विग्रहवाक्यं पश्यतु, चिन्तायां मग्न, चिन्तायां सप्तमी विभक्तौ अस्ति। चिन्तायां कथं? यथा लतायां तथैव चिन्तायां, अत्र सप्तमी विभक्ति, अतः सप्तमी तत्पुरुष समासः। पुनः पङ्कोद्धारः, पङ्कस्य उद्धारः, पङ्कस्य अत्र षष्ठी विभक्ति, यथा बालकस्य, रामस्य, तथैव पङ्कस्य, अत्र षष्ठी विभक्ति, अतः समास नाम भवति षष्ठी तत्पुरुषः। पुनः प्रतिदिनं, विग्रहवाक्यं किं भवति? आम, दिनं, दिनं प्रति, समासः भवति अव्ययीभाव। कथम् अव्ययीभाव? समस्तपदं पश्यतु, प्रतिदिनम्, अत्र प्रति अव्ययपदम्, अतः अव्ययीभावसमासः भवति। पुनः कम्पितकण्ठेन, कम्पितकण्ठेन, कम्पितः कण्ठः यस्य सः, अत्र बहुव्रीहि समासः, अन्यार्थप्रधानः बहुव्रीहि, इति यस्य कण्ठः कम्पितः सः कम्पितकण्ठ। तदनन्तरं तत्र तृतीया विभक्तौ कम्पितकण्ठेन। पुनः यथेच्छम्, अत्र इच्छाम् अनतिक्रम्य, अव्ययीभावसमासः, यतः अत्र यथा इति अव्ययपदमस्ति। प्रतिमार्गं, मार्गं, मार्गं प्रति, अत्रापि अव्ययीभावसमासः, यतः हि प्रति इति अव्ययपदम् अत्र अस्ति। तर्हि अधुना विषयगतप्रश्नाः प्रष्टव्यः, उत्तराणि संस्कृतभाषया कथयतु। अस्याः कथायाः कः लेखकः अस्ति? आम्, प्रोफेसर् केशवचन्द्र दासः। पुष्करण्याः नाम किम् अस्ति? कः वदिष्यति पुष्करण्याः नाम? आम्, पुष्करण्याः नाम पद्मिनी। पुनः कथं जनाः रुग्णाः भवन्ति? इति रोगग्रस्ताः भवन्ति। आम्, प्रदूषितं जलं पीत्वा जनाः रुग्णाः भवन्ति। किं भवन्तः प्रदूषितं जलं पिबन्ति? न, विद्यालये, महाविद्यालये
प्रदूषित जलम न मिलति तथा शुद्ध जल व्यवस्था अस्ति भवन्तः शुद्ध जलम पिबन्तु सुस्थाः भवन्तु। पुनः अपरः एक प्रश्न, महामत्स्यस्य संधानं कुत्र न प्राप्तम्? पुष्करिण्यां महामत्स्यस्य संधानं न प्राप्तवान्, परन्तु शुद्धजलं ते प्राप्तवन्तः, येन ग्रामजनाः रोगमुक्ताः सञ्जाताः। धन्यवादः छात्राः, अद्यतन पाठः समाप्तः, अत्र किमपि काठिन्यं नास्ति, संस्कृतं सरलं, कथा सरला। अस्तु, पुनः आगामिनि वर्गे पाठयिष्यामि। तावत् शुभमस्तु, नमो नमः। आज आपने देखा यद्भूत हितम तत्स्यतम का द्वितीय भाग। ऐसे ही अनेक संस्कृत कार्यक्रम हम आपके लिए प्रस्तुत करेंगे अगले अध्याय में। विदाई दीजिए, नमस्कार।